सर्वं जगदिदं तत्तो ध्रीस्ते सर्वं जगदिदं ते एलयमीश्वरे सर्वं जगदिदं त्वयि प्रीते त्वां भोगो विरापो नलो निलो नमः त्वां चत्वारि प्रजामि त्वं वरत्रयाधीनः तमवस्थात्रयाधीनः तं देहप्रयाधीनः तं कालप्रयाधीनः तं मूलाधारस्थितः त्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायन्तरित्यं त्वां ब्रह्मास्तं षडस्तरदरस्तमिदरस्मगणस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभोद्भवस्वर गणादे पूर्वोच्चार्यवर्णाद्ये स्तरणन्तरमनस्वारपरतरः हरधे दर्शितं दारेण रुद्रमेकत्तव वनस्वरूपम् जगारोर्भरूपं मगारो मध्यमरूपमनस्वारस्यान्तरूपं वेन्दोरुत्तररूपं नाम सन्धानं साम्प्रदासन्देहस्तेष गणेशविद्या गणगणजहेतिस्ति गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं वासवं कुशधारणं प्रदं च वरदमस्ते प्राणं भोगो सकद्भजं रक्तं लम्बोदरं सोत्पकर्णकं रक्तवासुतं रक्तगन्धानिलिप्ताङ्गं रक्तवोस्पेशवोदितं भक्तान्तकं प्रणं देवं जगत्कारणमस्थितमादप्रबोधं प्रतिष्ठ्यादिप्रकृते पुरुषा परः एवं ध्यायद्यो नेत्यं स योगी योगिनां परः नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमः एकतन्त्रवधेधियो धीते स्तरं भवोयाय गणपते सतर्वविघ्नेन वाच्यते सकर्वत्र गुणभैरदशपञ्चमहाभाभा प्रवच्यते शायमदीयानो लिखितकृतं पापं नाशयति प्राप्तमदीयानो राग्यगिदं पापं नाशयति सायं प्रातपरयोगिन्यानो अपाको भवति सर्वात्रदीयानो पवित्नो भवति धर्मार्थकां मोक्षं च विन्दतीदमतर्वजस्समजस्याय निरेयं यो ज्योतिमोहाब्दाः सरसभावीयां भवति सहस्रावर्तनां यय्यैकामवधीते त्वां तमनेन सादरे अनेन गणपतिमनसञ्चरिषवाग्मी भवति च तथ्या मनस्यञ्चवति सविज्ञावान् भवति हेत्याधर्वणभार्यं ब्रह्मार्यावरणं विद्दलविधेति कदाचनेति यो धर्वान् पुरीयति समयश्रवणात्तमो भवति यो लालीयति शेषोवान् भवति सवेज्ञावान् भवति यो मोदकशास्त्रेण चरितमां चितफलभवाप्नोति यस्याध्यासविद्धर्यते सर्वं लभते आस्तोरां वडनविग्रहेत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महारद्धप्रतिमा सञ्चितो भाजत्वा चेत्तमन्त्रो भवति महाविघ्ना प्रवच्यति महाघोषा प्रवच्यति महाभाव प्रवच्यति महामहावृत्यभावया प्रवच्यते सतर्वविद्भवति य
एवं वेद इत्युपनिषदः शहना भवति सहनो भनक्तो सह वीर्यं कृपवावहै तेजस्विनवदेतमस्तु महामृत्युजावहै ॐ शान्तिः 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 ॐ मङ्गलं भगवान् विष्णुमङ्गलं गरुडध्वजमङ्गलं पुण्डरीकाक्ष मङ्गलाय हरिः माधवो माधवो विष्णु माधवो माधवो हरिस्वरतिशाधवो नित्यं सर्वकार्येषु माधवः श्रीगणेशाभिकाभ्यां नमो नमाध्यायेभ्यां समर्पयामि प्रार्थनापूर्वकं नमस्करोमि अथ रक्षामि।